चिकित्साक्रमः। हेमन्तपुरनामके ग्रामे विवेकवर्धनः नाम वैद्यः निवसति स्म। समर्थः चिकित्सकः इति तस्य कीर्तिः सर्वत्र प्रसृता आसीत्। राज्यस्य सुदूरग्रामेभ्यः अपि जनाः चिकित्सार्थं तस्य गृहम् आगच्छन्ति स्म। प्रतिदिनं प्रातः सः जनानां चिकित्सां करोति स्म। अपराह्णे च शिष्यान् आयुर्वेदशास्त्रं बोधयति स्म। ये रोगिणः चिकित्सार्थं तत्समीपम् आगच्छन्ति स्म, ते सर्वे सन्तोषेण एव चिकित्साशुल्कं दत्त्वा गच्छन्ति स्म। यतः विवेकवर्धनेन दत्तम् औषधं निश्चयेन रोगं निवारयति स्म। एकदा कश्चन रोगी चिकित्सार्थं तस्य समीपम् आगतवान्। वैद्यः तं पृष्टवान्, ह्यः रात्रौ किं खादितं भवता इति। रोगी अवदत्, यवागुः पलाण्डुखण्डैः सह सेविता इति। एवम् इति उक्त्वा योग्यम् औषधं दत्त्वा चिकित्साशुल्कत्वेन रूप्यकद्वयं ततः स्वीकृतवान् वैद्यः। अपरः रोगी यदा गतः तम् अपि अपृच्छत् वैद्यः, ह्यः रात्रौ कः आहारः सेवितः भवता इति। भोजने अन्नं, सूपः, व्यञ्जनं च आसीत्। पायसम् अपि आसीत् भोजने। भोजनोत्तरम् एकम् आम्रफलं खादितं मया इति अवदत् रोगी। तस्मै औषधं दत्त्वा ततः 10 रूप्यकाणि शुल्कत्वेन स्वीकृतवान् वैद्यः। रोगी ससन्तोषं तावत् धनं दत्त्वा निर्गतवान्। ततः तृतीयः रोगी आगतवान्। तम् अपि पृष्टवान् वैद्यः, भवता ह्यः रात्रौ किं सेवितम् इति। ह्यः रात्रौ मया अजमांसनिर्मितं भक्ष्यं सेवितम्। मत्स्याः च खादिताः, किञ्चित् मद्यं च सेवितम् इति अवदत् रोगी। तस्मै अपि यथायोग्यम् औषधं दत्त्वा शुल्कत्वेन 20 रूप्यकाणि स्वीकृतवान् वैद्यः। रोगी ससन्तोषं तावत् धनं दत्त्वा निर्गतवान्। वैद्यस्य पार्श्वे एव उपविष्टः सुहृत् नारायणः एतत् सर्वं कुतूहलेन परिशीलयन् आसीत्। वैद्यस्य चिकित्साक्रमः तस्मै अरोचत। किन्तु वैद्यः एकैकम् अपि रोगिणं ह्यः रात्रौ किं सेवितम् इति किमर्थं पृच्छति इति तेन न ज्ञातम्। सर्वेषां रोगिणां निर्गमनस्य अनन्तरं सः वैद्यं तस्य कारणं पृष्टवान्। तदा वैद्यः मन्दहासपूर्वकम् उक्तवान्, गतदिनस्य भोजनस्य विषये प्रश्नं पृष्ट्वा अहं रोगिणः अर्थस्थितिं जानामि। तस्य आर्थिकस्तरम् अवगत्य चिकित्साशुल्कं सूचयामि। अतः मया सूचितं चिकित्साशुल्कं सन्तोषेण दत्त्वा गच्छन्ति रोगिणः। तावदेव न, रोगी किं सेवितवान् इति यदा ज्ञायते तदा तस्य आहारपद्धतिः, ततः रोगस्य कारणं चापि ज्ञायते। आहारविहारादीनाम् असंयमतः एव बहवः रोगाः उत्पद्यन्ते। निर्धनानां रोगाः पोषकाहारभावतः भवन्ति। धनिकानां रोगाः अधिकाहारसेवनतः अजीर्णतः च भवन्ति प्रायः। रोगस्य अपरम् अपि कारणं भवति आहारांशानां कुमिश्रणम्। बहवः न जानाति यत् केन सह किं सेवनीयम् इति। क्षीरस्य पानात् पूर्वम् अनन्तरं वा लवणांशाहारस्य मांसमदिरादीनां वा सेवनं न युक्तम्। आहारस्य कुमिश्रेण आहारः विषायते, ततः रोगाः उत्पद्यन्ते। ऋतुम् अनुसृत्य अपि आहारः सेवनीयः भवति। कस्मात् ऋतौ कः आहारः सेवनीयः, कीदृशः आहारः त्याज्यः इति आयुर्वेदग्रन्थे उक्तम् अस्ति। अतः ऋतुचर्या अवश्यं पालनीया। एवम् आहारसेवनक्रमस्य ज्ञानं चिकित्सायां नितराम् उपकरोति। अतः एव मया दत्तम् औषधं सर्वदा फलं ददाति एव इति। विवेकवर्धनस्य चिकित्साक्रमं दृष्ट्वा नारायणः नितरां सन्तुष्टः। सः तं बहुधा अभिनन्दितवान्। कथा समाप्ता।